पूर्ण विजय संकल्पोऽस्माकं सतत परिश्रमशीलवताम् आयुगम विरतमनुवर्तत इह राष्ट्रधर्म समुपासनम् वंदे मातृभुवं वंदे वंदे जगदम्बां वंदे। वार्तावल्यां नूतने अंके भवतः सर्वान् राष्ट्रधर्म समुपासकान् मातृभूमि सेवकान् च दर्शकान् अहं गवीषद् द्विवेदी वंदे। अयि स्वातन्त्र्य प्रियाः प्रियदर्शकाः ऋचायाः अपि स्वागतभावयुतं नमस्कारं स्वीकुर्वन्तु। ऋचे नूतनत्वं परिपालयन्तः अद्य पुनः नवीनं किञ्चित् उपस्थापयितुम् अत्र नूतने विशेष परिसरे उपस्थिताः वयम्। आम्, राष्ट्रीय समर स्मारकमेतत्, यत्र देशाय हुतात्मानः वीराः अस्माभिः सह परोक्षरूपेण नाम्ना च विराजन्ते। एतान् एव स्वातन्त्र्यवीरान् स्मरन्तः प्रस्तुमः अद्यतनं स्वातन्त्र्यपरं सुभाषितम्। ज्ञानं विरक्तिरैश्वर्यं शौर्यं तेजो बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिर्धैर्यं मार्दवमेव च। ज्ञान, वैराग्य, धन, शौर्य, शक्ति, बल, स्मृति तथा स्वतंत्रता, कौशल, दीप्ति, धैर्य एवं कोमलता से युक्त होना ही जीवन का लक्ष्य होना चाहिए। The goal of life should be to be equipped with knowledge, disinterest, wealth, bravery, power, strength, memory, independence, skill, brilliance, patience, and tenderness. सुमधुरं सुभाषितम्। एतानि सुभाषितानि अपि ज्ञानं प्रदाय अस्मान् विचार स्वातन्त्र्याय प्रबोधयन्ति। सत्यं, सुभाषित प्रस्तुते अनन्तरम् अधुना क्रमः अस्ति देश विदेश घटनानां प्रस्तुतेः। दर्शकाः पश्यन्तु तावत् गत साप्ताहिकीः विविध घटनाः भवन्तः अस्मदीयेन प्रवाहि वार्ता माध्यमेन। प्रधानमंत्री नरेंद्र मोदी दृश्यश्रव्य माध्यमेन पश्चिम बंगाल राज्ये क्षेत्रीय पंचायती राज परिषदं सम्बोधितवान्। विपक्षं भर्त्सयन् सः उक्तवान् यत् विपक्षीयाः अविश्वास प्रस्तावे मतदानात् भीताः। वयं संसदि तेषाम् अविश्वास प्रस्तावं पराजितवन्तः। तत्रैव ममता प्रशासनमपि कट्वालोचयत् प्रधानमन्त्री। भारतस्य G20 समूहस्य अध्यक्षतायाः अन्तर्गतं भ्रष्टाचार विरोधि मन्त्रिस्तरीय उपवेशनं कोलकाता नगरे आयोजितम्। उपवेशनस्य अध्यक्षतां डॉ जितेन्द्र सिंहः अकरोत्। उपवेशने प्रधानमन्त्री नरेन्द्र मोदी दृश्य सन्देशे उक्तवान् यत् भ्रष्टाचारस्य सर्वाधिकः प्रभावः निर्धनेषु वञ्चितेषु च भवति। संसदः ऐषमः प्रावृट्सत्रं सम्पन्नताङ्गतम्। सदनयोः विविधानि प्रमुखानि विधेयकानि अभ्युपगतानि। सदनद्वये विरुद्धाचरणाय अधीर रञ्जन चौधरीः, राघव चड्ढाः च निलम्बितौ। अविश्वास प्रस्तावे च प्रधानमन्त्रिणा भर्त्सितः विपक्षः। नवदिल्ल्याः प्रगति मैदानस्थले हर घर तिरंगा इत्याख्या द्विचक्रिका यात्रा समाचरिता, यत्र केन्द्रीय मन्त्रिणः सांसदाः च सहभागं कृतवन्तः। उपराष्ट्रपतिः जगदीप धनखड़-वर्यः त्रिवार्णिक द्विचक्रिका क्रमं हरितध्वज प्रदर्शन पुरस्सरं प्रवर्तितवान्। एषा यात्रा इंडिया गेट स्थलं परिक्रमां कृत्वा कर्तव्यपथं ततः च मेजर ध्यानचंद प्राङ्गणं समागत्य सम्पन्ना जाता। स्वातन्त्र्यतायाः अमृत महोत्सवान्तर्गतम् आरब्धं मेरी माटी मेरा देश इत्येतत् अभियानम् समस्त देशस्य पञ्चायतेभ्यः आगतया मृत्तिकया दिल्ल्यां कर्तव्यपथे निर्मास्यते अमृतवाटिका। हुतात्मनां स्मृतौ आयोज्यमानाः सन्ति विविध कार्यक्रमाः। दिल्ली संस्कृताकादम्या स्वातन्त्र्य दिवसम् आलक्ष्य आयोजितम् अखिल भारतीयं संस्कृत कवि सम्मेलनम्। आमन्त्रिताः कवयः अत्र स्वरचितं देशभक्तिपरं काव्यपाठं प्रस्तुतवन्तः। बर्लिन नगरे विश्व धनुर्धर प्रतियोगितायां भारतस्य अदिति स्वामी इतिहासं लिखितवती। स्वर्णपदकं विजित्य व्यक्तिगत पदकम् अर्जितवती संसिद्धा सा प्रथमा भारतीया। भारतेन वर्ल्ड यूनिवर्सिटी गेम्स इति प्रतियोगितायां भद्रतमं श्रेष्ठं च प्रदर्शनं कृतम्। एतस्यां प्रतियोगितायां भारतेन 11 स्वर्णपदकानि, 5 रजतपदकानि, 10 कांस्यपदकानि च अवाप्य आहत्य 26 पदकानि विजित्य कीर्तिमानं रचितम्। प्रवाहः जीवनस्य कश्चन मुख्यः अङ्गभूतः।
यतः विना प्रवाहं जीवनम् अवरुद्धम् इव भवति। पुनश्च यदि प्रवाहः न स्यात् तर्हि भूतभवद्भविष्याणां क्व गतिः। तथ्यमेतत्। विना ऐतिह्यं स्वीय संस्कृतेः प्रतीकतत्त्वानामपि ज्ञानं न भवेत्। अतः अद्यतने अंके तादृशस्य एव प्रतीकभूतस्य दिल्ली स्थितस्य लालकिला इत्यस्य अर्थात् रक्तदुर्गस्य विषये जानीमः वृत्तविशेषमाध्यमेन। स्वातंत्र्य विषयः यदा विशदीकरिष्यते तदा अवश्यं हि ऐतिहासिकदृष्ट्या बहुविध प्रतीकतत्त्वानाम् अपि अकस्मात् स्मरणं कस्य राष्ट्रभक्तस्य हृदि न सम्भवेत्। अथ कस्मै अस्ति प्रच्छन्नमेतत् यत् एषु एव स्वातन्त्र्यविषयस्मारकेषु प्रतीकभूतेषु अन्यतमत्वेन राराज्यते दिल्लीस्थः ऐतिहासिकः रक्तदुर्गः इति। रक्तदुर्गस्य निर्माणमारब्धमासीत् मुगलशासकस्य शाहजहां इत्यस्य शासनकाले 39-1600तमे वर्षे। वस्तुतः उस्ताद हमीद, उस्ताद अहमद इत्येतौ आस्तां रक्तदुर्गस्य मुख्यौ निर्मातारौ। मुगलशासकः शाहजहां इत्यसौ यमुनायाः समीपे निर्मिते एतस्मिन् भव्ये दुर्गविशेषे नदीमार्गेण एव प्रथमतः प्रविष्टवान् इत्यपि किञ्चन विशेषम् ऐतिह्यम्। ततः एष एव रक्तदुर्गीय परिसरः शनैः शनैः अनेकासाम् ऐतिहासिकघटनानां साक्षित्वम् अभजत। विशेषतः तु आङ्ग्लेयदासतां प्रतीकर्तुं बहादुर शाह जफरस्य नेतृत्वे 57-अधिक-1800तमे वर्षे इतः एव प्रथमतः स्वातन्त्र्यभेरी निनादितं गता। इतः परं रक्तदुर्गः तु जातः आङ्ग्लशासनस्य आरक्षीस्थात्रमात्रम्। ततः स समयः अपि आयातः यदा नेतृवरस्य सुभाषचन्द्रबसोः दिल्लीं चलता इत्युद्घोषस्य आश्रयस्थलत्वमपि एषः रक्तदुर्गः एव अभजत। वस्तुतः एतेन हि रक्तदुर्गेण न केवलं मुगलशासनस्य वैभवं विलासित्वमेव प्रत्युत विपन्नत्वमपि दृष्टम्। आद्य स्वातन्त्र्यसङ्ग्रामस्य उन्मेषः समारम्भः च वीक्षितः। आङ्ग्लशासनस्य आधिपत्यं नैष्ठुर्यमपि यथा कालमनुभूतम्। अथ राष्ट्रियभावनायाः क्रान्तिवाहकानाम् अखिलदेशस्तरे गुञ्जायमानः समुद्घोषस्वरः अपि प्रत्यक्षतः विशेषतः च संश्रुतः। अत एव आङ्ग्लशासनतः स्वातन्त्र्यसमर्जनात् पश्चात् एषः ऐतिहासिकः रक्तदुर्गः स्वतन्त्रभारतस्य प्रथमध्वजोत्तोलनस्य ऐतिह्यम् अपि स्वस्मिन् समाविशन् अद्यापि स्वातन्त्र्यदीप्त्या युगयुगान्तरेभ्यः प्रकाशते तमाम्। यतः ऐतिह्यं हि भवति बहुधा प्रकाशकं समुन्नत भव्य भविष्ययोः। वार्तावलीवृत्तं डीडी न्यूज़। ज्ञातं रक्तदुर्गस्य तत्र ध्वजारोहणस्य च माहात्म्यम्। अधुना सरामः अग्रिमं प्रभागं प्रति। वार्तावल्याः तर्ज्या प्रभागान्तर्गतसंवादाय अस्माभिः सह राराज्यन्ते प्रख्यात विद्वांसः, शिक्षाविदः, कथाकाराः, भारतीय संस्कृतेः सम्पोषकाः, तुलसीपीठाधीश्वराः, जगद्गुरवः, रामभद्राचार्यवर्याः। आगच्छन्तु पश्यामः स्वामिभिः सह साधितम् एतं संवादम्। अत्र भवते संस्कृतशास्त्र विशारदाय अध्यात्मगुरवे स्वामी रामभद्राचार्यवर्याय सश्रद्धं नमः।
पूर्वमहं स्वस्ति वचांसि व्याहरामि स्वस्तिस्तिवो मंडित पंडितेभ्यः स्वस्तस्तु विज्ञानमखंडितेभ्यः स्वस्तस्तु संपादित गौरवेभ्यः स्वस्तिस्तु संतोषित वैभवेभ्यः। अस्तु आचार्यवर्य, अष्टाध्याय्याः वृत्तित्रयं भवता अचिरात् एव प्रकाशितम्। एतस्य वृत्तित्रयस्य किञ्चित् वैशिष्ट्यं विज्ञापयतु। तत्र पाणिनेः अष्टाध्यायीम् अधिकृत्य मया तिस्रो वृत्तेः लिखिताः। प्रथमा वृत्तिः रामभद्र्या वृत्तिर्गद्ये वर्तते, द्वितीया वृत्तिः राघवतोषिणी वृत्तिः पद्ये वर्तते। इदं श्रुत्वा भवन्तः निश्चितम् आश्चर्यान्विताः भविष्यन्ति यत् अस्यां वृत्तौ मया न्यूनातिन्यूनं 50,000 श्लोकाः लिखिताः। अतएव 8 भागेषु प्रकाशिता सा ग्रंथ विशिष्टि। अतएव द्वितीया वृत्ति राघवतोषिणी वृत्ति संस्कृत पद्ये, तृतीया हिंद्यां वर्तते रामप्रसादिनी वृत्ति। उदाहरण रूपेण एकं सूत्रमहम् उपस्थापयामि। यथा इको यणचि, तत्र गद्यमयी वृत्तिः वर्तते, संहितायाम् इत्यधिकारः। तस्मिन्नित निर्दिष्टे पूर्वस्य इत्यस्याः परिभाषातः तस्मिन् इति निर्दिष्टे पूर्व समग्राणि 4 पदान्यत्र आगच्छन्ति। एवं स्थानेन्तरतमः इति संपूर्णं परिभाषासूत्रम् उपतिष्ठते। अतएव अचि निर्दिष्टे पूर्वस्य इकः अंतरतमो यण इति तत्रत्यम् अर्थं निगदामो वयम्। अजब व्यवहित पूर्वोत्तर विशिष्टस्य स्थाने अंतरतमो यण भविष्यति इत्यत्रत्यर्थः। एवं एतस्यैव सिद्धान्तस्य श्लोकबद्धता एतस्यैव हिंद्याम आज के परे रहने पर व्यवधान रहित पूर्व के स्थान पर अंतरतमयण हो, जैसे शुद्धोपास्य है। एवं विधानी सर्वाणि सूत्राणि मया व्याख्यातानि। संस्कृत शास्त्र धुरंधरः भवान् काव्य प्रणयने अपि विदग्धः। शास्त्र काव्यस्य प्रयोग विशेषं कृपया अत्र प्रस्तौतु। इत्थं वर्तते काव्यस्य द्वेधा गतिः। केचन काव्यशास्त्रं कथयन्ति, केचन शास्त्रकाव्यं कथयन्ति। काव्यशास्त्रं यत्र काव्यप्रधानं शास्त्रं भवति, शास्त्रकाव्यं यत्र शास्त्रप्रधानं काव्यं भवति। यथा भट्टिकाव्यं शास्त्रप्रधानं काव्यं वर्तते। अर्थात् काव्यं माध्यमीकृत्य व्याकरणस्य जटिलानां फक्किकानां तत्र प्रकाशनं वर्तते। मया प्रयासः कृतः यत् अयं सिद्धान्तद्वय विशेषः जनता जनार्दनस्य दृष्टिमाचुम्बेत्। अतएव उभयं मया कृतं। भार्गवराघवीयं मदीयं काव्यशास्त्रं वर्तते। नचिरात् प्रकाशितं रामानन्दाचार्यचरितं शास्त्रकाव्यं वर्तते। तत्र दर्शनस्य सिद्धान्ताः श्लोकबद्धाः कृताः। भार्गवराघवीये काव्यसिद्धान्ताः क्वचित् दर्शनं तत्र उपस्थापितं। तत्र काव्ये यथा एकं श्लोकम् अहं
प्रस्तोतुम चिकीर्षमि त्रैलोक्य लावण्य ललाम लक्ष्मीर त्रैलोक्य लावण्य ललाम लक्ष्मीर लक्ष्म्याश्च लक्ष्मी रघुराज रघुराज लक्ष्मी लक्ष्मीर बसंती विदेहि गेहे लक्ष्मी सहस्रम लघयांचकार। एवं दार्शनिक सिद्धांता में काव्यबद्धा कृता स ग्रंथ सांप्रतम लोकार्पणाधीनो वर्तते मोदी महाभागानां करसरोहाभ्याम लोकार्पितं भविता स ग्रंथ विशेषः तदा युष्माकम् अहं दृढं प्रत्यमे। स्वतंत्रताया विषये सद्य एव किंचित विरचितं चेत् कृपया श्रावयन्तु। स्वतंत्रताया विषये तु मया जीवनस्य प्रारम्भिकक्षणे यदा अहं 16 वर्षीय आसम् तदेव मया आजाद चंद्रशेखर चरित नामकं खंडकाव्यं विधाय। तत्र आजाद चंद्रशेखरः यदा वर्तते त्रयोदश वर्षः तदा वाराणस्यां लहुराबीर स्थाने निगृहीतः दंडाधिकारिभिः और तस्मै दंड विधानं यदा कृतं तदा मम तत्रत्यं श्लोकं स्मरामि। यदा यदा वेत्ररता प्रहारं तस्मिन् सकोपोनुचरश्चकार तदा तदा सिंहरमेण वीरो जगर्ज बालो जय भारतेति। एवं विधानि सन्ति। तत्र बहूनि श्लोक ललामानि। तो स्वतंत्रतायाः विषये तो मया बहुलिखितं। यत्रत्ययो सारिपुरक्तपान संकल्प संकल्पित चित्तवृत्तिः अद्यापि लक्ष्मीर् हृदि कातराणां ओजस्वी भावं प्रगुणीकरोति। दृष्टं विधात्रा तुलनां न जाति जगत्त्रयं सम्प्रति भारतस्य तद्भारतान्यूनमनो ममुष्य नाम नेमाक्षरेण नेमाक्षरेण जगद विधायि। एवं विधानि बहूनि उत्प्रेक्षा विशिष्टानि वस्तूनि सन्ति। ये जनाः संस्कृत मुग्धाः सन्ति, संस्कृत भीताः वा भवन्ति, तान् उद्देश्य संस्कृतस्य विषये भवान् किं सन्देशयति? न भेत्तव्यं हि संस्कृतात्। ये भारतीयां संस्कृतिं जिज्ञासन्ते तेषां कृते संस्कृतज्ञानम् आवश्यकं वर्तते। तत्र मया अतएव मया गीतं रामायणे संस्कृतगीतानि लिखितानि। यथा जयदेवः लिखति श्रितकमलाकुचमण्डल धृतकुण्डलये कलितललित वनमाल जय जय देव हरे। तथैव मया लिखितं सुभग सरासन सायक रघुनायक हे कटी तटल शीत निसंग जय जय राम हरे। इदं निर्भ्रान्ततया निगदितुं शक्नोमि यदि गीतगोविन्दे जयदेवेन उच्छृङ्खल शृङ्गारस्य चर्चा कृता। घटे जघनमपधानम् इत्यादिषु तादृशं मया न कृतं। मया मर्यादा पुरुषोत्तमस्य मैथिली मनोरमस्य समनन्तकोटि ब्रह्माण्डनायकस्य करकमलकलित चण्डचापसायकस्य वदन शशाङ्क सान्द्र सौन्दर्य विडम्बित कोटि कोटि पंचसायकस्य दिनकरकुल सरोजित नायकस्य भगवतो रामचन्द्रस्य मर्यादामयं चरित्रं समचर्चि। यद् गायं गायं यं ध्यायं ध्यायं यं नामं नामं यं स्मारं स्मारं जनाः स्मर पीडां व्यपोह्य भारतीयाखण्डतां रक्षितं दृढव्रता भविष्यन्तीति मदीयः वर्तते कश्चन निरत्यः प्रत्ययः।
स्वामी रामभद्राचार्य वर्येभ्यः वार्तावली परिवारस्य पक्षतः धन्यवचांसि विज्ञापयामि। नमो नमः। अहम अनुगृहीतोऽस्मि। आयुष्वाद आशीर्वादाः प्रदीयन्ते यथा कालं फलन्ते। सम्यक् मन्येऽहं यत् ज्ञानप्रदम् एतादृशं संवादं श्रुत्वा भवन्तः सर्वे दर्शकाः निश्चयेन एव लाभान्विताः स्युः। सत्यं ऋचे स्वामी वर्याणां स्वातन्त्र्य श्लोकं श्रुत्वा तु संस्कृतभाषायां रचितानि गीतानि एव स्मर्तुमस्ति आगतः एषः कालविशेषः। वस्तुतः संस्कृतभाषायां न केवलं गीतानि एव रचितानि प्रत्युत रच्यमानानि अपि। सर्वथा सत्यमुक्तम्। अस्तु वदतु भवती यत् स्वातन्त्र्यगीतानां स्यात् परिगणनं यदि तर्हि किं गीतम् अधिकं रोचते भवत्यै? मह्यं तु रोचते भारतभुवं प्रति प्रणतिभावप्रवर्धकं वन्दे मातरम् इति गीतम्। शोभनं। दर्शकाः वन्दे मातरम् इत्येतत् गीतं तु अस्मदीयं राष्ट्रगीतमपि। आम्, अथ ननु कः राष्ट्रभक्तः बङ्किमचन्द्र चट्टोपाध्याय रचितं राष्ट्रगीतमेतत् विस्मरेत्? दर्शकाः स्वतन्त्रतायाः अमृतमहोत्सवारम्भे राष्ट्रगीतमेतत् स्वीयस्वरेण प्रस्तुतमासीत् प्रसिद्धेन गायकेन हरिहरन् वर्येण। तदेव हरिहरन् स्वरसमलङ्कृतं गीतम् अधुना प्रस्तोतुमस्ति अवसरः। दर्शकाः अधुना तु अद्यतन्याः वार्तावल्याः समापनस्य आगतः अस्ति कालः अपि। तावत् अनुज्ञापयन्तु अस्मान् आगामी सप्ताहे पुनरागमनाय इति सूचयन्तः परम् एतन्मध्ये शृणुमः श्रावयामः च राष्ट्रगीतम्। अथ गीतश्रवणेन सहैव सदैव भारतमातरम् अहर्निशं सश्रद्धं स्मरामः। वन्दे मातरम्, वन्दे मातृमातरम् च। ज्योत्स्ना पुलकितयामिनी फुल्लकुसुमित ध्रुमदलशोभिनी शुभ्रज्योत्स्ना पुलकितयामिनी यामिनी पुलकितयामिनी शुभ्रज्योत्स्ना पुलकितयामिनी फुल्लकुसुमित ध्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदा वरदा सुखदा वरदा मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरम्। सप्तकोटिकण्ठ कलकल निनाद करले सप्तकोटिकण्ठ कलकल निनाद करले सप्तकोटि भुजै कर कर बाले बोला कैनो माया तो बोले बहुबलधारिणी नमामि धारिणी रिपुदलवारिणी मातरो
श्यामलां सरलां सुष्मितां भूषितां धरणीं भरणीं मातरं वन्दे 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 मातरम्।